सर्वं पुनः कुर्मः। इदानीं प्रथमतः मङ्गलाचरणं कुर्मः। तस्मात् अहं माताजी कृते प्रार्थये। माताजी कृपया मङ्गलाचरणं करोतु। अस्तु महोदय, धन्यवादः। श्रीराम लक्ष्मण शुक राम भूरवतु गौरामलामितमहो हा रामरस्तुत यशो राम कान्तिसुतनो राम लब्धकलः स्वाराम वर्यरिपुवी रामयर्धिकरची रामलावृतकटे स्वारामदर्शन जमा रामया गतसुघोरा मनोरथहर रामेन्द्रणां हृदभिरामे नराशिकुलभीमे मनोद्य रमता गोमेदिनी जयितपो मे यगाधिसुतकामे निविष्टमनसि श्यामे सदा त्वयि जिता मे यतापसजरा मे गताधिकसमे भीमेश चापदलना मे यशौर्यजितवा मे क्षणे विजयिनी रामा शिरो मणिधरा मा समेत बलरामानुजाभिदरथिम् व्योमासुरान्तकरते मारता तदिश मे माधवाङ्घ्रिकमले व्योमासुरान्तकरते मारता तदिश मे माधवाङ्घ्रिकमले कामार्तभौमपुररामावलि प्रणय वामाक्षि पीततनुभा भीमाहिनाथ मुख वैमानिकाभिमत भीमाभिवन्द्य चरण भीमाहिनाथ मुख वैमानिकाभिमत भीमाभिवन्द्य चरण भीमाहिनाथ मुख वैमानिकाभिमत भीमाभिवन्द्य चरण। हरे कृष्ण। हरे कृष्ण माताजी, धन्यवादः भूरिशः। बहु सुन्दरं, बहु समीचीनं। भीमाभिमता इति बहु उत्तमरीत्या वर्णितमस्ति। 12 स्तोत्र इति बहु समीचीनं। दशावतारस्तु अत्र केवल रामस्य कृते साहित्यं स्वीकृत्य उक्तवती। धन्यवादः। अस्तु, तर्हि विषय तु बहु गम्भीरम् एव। रामायणे संस्कृतम् इति महोदयेन स्वीकृतवान्। एतद् विषये अहं किञ्चित् वदामि इति। तत्तु बहु कुतूहलकर विषय एव। रामायणे संस्कृतम् अर्थात् रामायणं तु संस्कृतभाषायामेव अस्ति, परन्तु रामायणे अपि किमपि विषयानि सन्ति वा संस्कृतविषये, संस्कृत भाषाविषये अस्ति वा, तद्विषयं वक्तुम् इच्छति वा इति बहु कुतूहलकारी एतद् विषयमेव। तस्मात् सर्वे सम्यक् शृण्वन्तु। इदानीम् अहं महोदयेन स्वागतं करोमि। भवान् इदानीं प्रवचनम् आरम्भं कर्तुं शक्यते। ओम वंशी विभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। श्री गुरुभ्यो नमः। नमस्सभायै सभापति
यश्च सर्वेभ्यः अपि अत्र विद्यमानेभ्यः महोदयेभ्यः महोदयाभ्यश्च मम प्रणामः। यद्यपि न बहु अहम् एतद्विषये जाने, रामायणम् इत्युक्ते अत्यन्तं गभीरः विषयः, तथापि मम किञ्चित् मतिः किञ्चित् अत्र अहं प्रसारयामि। कतिचन विषयाः ये वक्तव्याः सन्ति तान् विषयान् अत्र अहं प्रस्तौमि। मुख्यरूपेण रामायणे संस्कृतं क्षन्तव्यः, मुख्यरूपेण रामायणे संस्कृतम् इति विषयः यद्यपि अस्ति, परन्तु मम मुख्यरूपेण अत्र यः विषयः भवति सः भवति संस्कृतभाषा लौकिकी भाषा आसीत्। तत्र रामायणे अपि तस्य प्रत्यक्षप्रमाणानि बहूनि दृश्यन्ते। रामायणं विहाय अन्येषु अपि ग्रन्थेषु भिन्नभिन्नशास्त्रेषु अपि संस्कृतं कथं प्राचीनभाषा प्राक् लोकभाषा आसीत् इत्यपि अहं विषयं तत्र उपस्थापयामि। बहुविधेषु शास्त्रेषु लोकभाषा संस्कृतम् आसीत्। मम वक्तव्यस्य आरम्भम् अहं, यद्यपि इदानीन्तनकाले तस्य वाक्यस्य पूर्णतया खण्डनं जायमानम् अस्ति, तथापि इदानीमपि केचन जनाः एतद्वाक्यं बहुधा वदन्ति। किं तद्वाक्यम् इति चेत् संस्कृतं मृतभाषा इति। तस्मात् पूर्वं नाम संस्कृतं मृतभाषा इति ये वदन्ति, तस्मात् नाम संस्कृतं मृतभाषा इति ये वदन्ति, तत्र मृतभाषा इति ते शब्दं प्रयुञ्जते। भाषा इति शब्दस्य प्रयोगः तत्र भवति। का नाम भाषा इति चेत् विचार्यते, भाष्यते अनया इति भाषा। यया भाषया व्यवहारः भवितुमर्हति, सम्भाषणं वयं कर्तुम् इच्छामः शक्नुमः च, सा भाषा इत्युच्यते। यः संस्कृतं मृतभाषा इति वदति, सोऽपि संस्कृतं भाषा अस्ति, सम्भाषणं योग्या, सम्भाषण अर्हा अस्ति इति वदन्ति। इत्युक्ते संस्कृतं भाषा अस्ति, अर्थात् संस्कृते व्यवहारः भवति। इत्युक्ते यः संस्कृतं मृतभाषा इति वदति, सोऽपि संस्कृतं भाषा अस्ति इति तु अङ्गीकरोति एव। भाषायाः परिभाषा उक्ता एव, भाष्यते अनया इति भाषा। परन्तु आधुनिककाले यदि वयं पश्यामः, भारते बहवः ग्रामाः सन्ति। मुत्तुरुग्रामः प्रसिद्धः शिवमोग्गानगरे, एवमेव भिन्न अन्येपि ग्रामाः सन्ति यत्र सर्वेपि ग्रामवासिनः संस्कृतेन व्यवहरन्ति। न केवलं ग्रामाः, संस्कृतगृहाणि बहूनि जातानि सन्ति। सहस्राधिकानि संस्कृतगृहाणि इदानीं निर्मितानि सन्ति। प्रत्यक्षम् अस्माकम् उदाहरणं भरतमहोदयस्य गृहमेव अस्ति। एतस्य गृहे सर्वेपि बालाः, एषः पत्नी, सर्वेपि एते संस्कृतेन व्यवहरन्ति इति अत्यन्तम् आनन्दस्य एषः विषयः। भवतु, मम विषये अहं प्रविशामि। काचित् उक्तिः बहु सुन्दरा सा उक्तिः वर्तते, बहुधा अस्माभिः श्रूयते। भारतस्य प्रतिष्ठेदे द्वे, संस्कृतं संस्कृतिस्तथा संस्कृतिस्संस्कृताश्रिता इति। भारतस्य प्रतिष्ठा द्वयमस्ति। किं किम्? एकं संस्कृतं, द्वितीया संस्कृति। तत्रापि संस्कृतिः संस्कृतम् आश्रिता, संस्कृतिः संस्कृतम् आश्रिता अस्ति। नाम विना संस्कृतेन संस्कृतिः भवितुं नार्हति। किं नाम संस्कृतम् इति चेत् सम्यक् कृतम् इति संस्कृतम्। नाम यत्र संस्कारः भवति,
तत् संस्कृतमित्युच्यते। संस्कारो नाम कीदृशः संस्कारः इति चेत् अग्रे एव काचित् उक्तिः श्रूयते। कश्चन पृच्छति किमर्थं काव्यादीनाम् अध्ययनं कर्तव्यम्? रामायणादि काव्यानि सन्ति, महाभारतादि काव्यानि सन्ति, शकुन्तलादिकं काव्यम् अस्ति, तस्य अध्ययनं किमर्थम् आवश्यकम् इति चेत् किमर्थं काव्यम् अध्येतव्यम् इति कश्चन पृष्टे केनचित् पृष्टे सति रामादिवद् वर्तितव्यं न च रावणादिवत् इति काचित् उच्यते, काचित् पङ्क्तिः। किमर्थं काव्यम् अध्येतव्यम् इत्युक्ते रामादिवद् वर्तितव्यं। रामे यथा मर्यादा पुरुषत्व मर्यादा गुणः आसीत्, सत्यगुणः आसीत्, निष्ठा आसीत्, पराक्रमः आसीत्, धैर्यम् आसीत्, पुत्रत्वम् आसीत्, अनन्तरं पत्नी पतित्वधर्मः आसीत्, सीतायां यथा पतिव्रता धर्मः आसीत्, लक्ष्मणे यथा भ्रातृत्वधर्मः आसीत्, आञ्जनेये यथा भक्तत्वधर्मः आसीत्, तत्तादृशैः अस्माभिः भाव्यम्। एवञ्च रावणादिवत् न वर्तितव्यम्। रावणे यथा पाण्डित्यं यद्यपि आसीत् तथापि अहङ्कारः, परस्त्रीगमनम्, एवञ्च अहमेव अत्यन्त पराक्रमी, एषः वनवासी, एषा वानरसेना मम किं वा कर्तुं शक्नोति इत्येतादृशाः भावाः तस्मै जाताः इति कारणेन किमुच्यते रामादिवद् वर्तितव्यं न च रावणादिवत्। तस्मात् काव्यम् अध्येयम्, तच्च काव्यं संस्कृतम्। अतः संस्कृतं नाम सम्यक् कृतं। सम्यक् नाम यत्र संस्काराः भवन्ति। संस्कारः नाम एतादृश भावाः एव संस्काराः इत्युच्यन्ते। एवञ्च संस्कृतं स्वयमपि काचित् संस्कारयुक्ता भाषा अस्ति। संस्कृतम् इत्युक्ते संस्कृतभाषा अपि संस्कृतभाषा अस्ति। संस्कृतभाषा संस्कृतभाषा अस्ति। कः अर्थः एतस्य वाक्यस्य? सुसंस्कृता भाषा अर्थात परिष्कारयुक्ता भाषा अस्ति संस्कृतभाषा। बहुवारं परिष्कार चालनी इति भवति, क्षम्यताम्, रोटिका निर्माणं कुर्मः, तस्मात् पूर्वं गोधूमः इति भवति, तस्य वयं पेषणं कुर्मः, पेषणानन्तरं गृहम् आनयामः। गृहानयन समये तत्र कदाचित् स्थूलकणाः अपि भवन्ति, कदाचित् भिन्न अन्य पदार्थाः अपि तत्र भवन्ति। तस्य परिष्कारार्थं वयं चालनीं स्वीकुर्मः। चालन्यां धूमं स्थापयित्वा चूर्णं स्थापयित्वा एवमेवमेवं कृत्वा परिष्कृतं यद्रूपं भवति तत् अस्माकं पार्श्वे भवति। तेन रोटिका निर्माणं भवति। रोटिका च अत्यन्त मधुरा स्वादिष्टा च भवति। चालनी उपयोगं यदि वयं न कुर्मः, साक्षात् यत् वयं गोधूमम् आनयामः, चूर्णं यदा आनयामः, तत् साक्षात् यदि वयं कुर्मः, रोटिका मृदु न भवति। मध्ये मध्ये ये स्थूलकणाः भवन्ति ते आगच्छन्ति, पुनः स्वादः अपि तादृशः न भवति। अतः संस्कारयुक्ता भाषा अस्ति संस्कृतभाषा। नाम संस्कारशब्दस्य एषः अपि अर्थः भवति, संस्कारशब्दस्य उत्तमगुणाः, उत्तमचरित्रम्, उत्तमव्यवहारः इत्यपि अर्थः भवति। अतः एक पंथ दो काज इति हिंदी भाषायां काचित् उक्तिः अस्ति। नाम मार्गः एकः एव, परन्तु कार्याणि बहुविधानि वयं साधयितुं शक्नुमः। तस्मात् संस्कृतम् अध्येयम्। कतिचन उदाहरणानि रामायणे संस्कृतविषये दृश्यन्ते, नाम संस्कारविषये। प्रथमं यद् मया संस्कारः उक्तः, तत् संस्कारविषये रामायणे कतिचन उदाहरणानि सन्ति। तानि एकवारम् अहं पठामि। पुत्रस्य विषये एषः श्लोकः अस्ति। नाम पुत्रः कीदृशः भवेत् तदुच्यते।
पुत्रशब्दस्य व्युत्पत्तिरेव बहु विचित्रा अस्ति। पुत् नाम कश्चन नरकविशेषः, तस्मात् त्रायते इति पुत्रः, तस्मात् रक्षति पितरं। पुत् नाम कश्चन नरकविशेषः, तस्मात् नरकात् त्रायते नाम रक्षति पितरान् पितॄन्, यः सः पुत्रः। इदानीं किं वयम् अहं भवान् भवती सर्वेपि पुत्रः इति भवितुं शक्नुमः वा? आत्मानं वयं पुत्रः इति वक्तुं शक्नुमः वा इति अस्माभिः चिन्तनीयम्। भवतु, स एव श्लोकः अत्रापि उच्यते, रामायणे अस्ति। पुन्नामो नरकात् यस्मात् पितरं त्रायते सुतः। पुत् नामक नरकात् यस्मात् पितरं त्रायते नाम रक्षति सुतः, तस्मात् पुत्र इति प्रोक्तः, तस्मात् सः पुत्रः इति प्रोक्तः। पितॄन् यः पाति सर्वतः, यः सर्वतः पितॄन् पाति सः पुत्रः इति उच्यते। अधुना परिस्थितिः का अस्ति? वयं रामायणं पश्यामः, रामायणं पठामः, रामायणं शृणुमः। केन नाम विद्वत्मन्याः, वयं विद्वत्मन्याः इति कश्चन शब्दः अस्ति। पण्डितमन्यः, पण्डितः भिन्नः, पण्डितमन्यः भिन्नः। पण्डितशब्दस्य कः अर्थः? पण्डितः इत्युक्ते विद्वान् व्यक्तिः, अत्यन्तश्रेष्ठः व्यक्तिः। परन्तु आत्मानं पण्डितं मन्यते, यद्यपि पण्डितः नास्ति, परन्तु सः आत्मानं अहं पण्डितः अस्मि इति आत्मानं सः वदति, अन्ये न वदन्ति। आत्मानं पण्डितं मन्यते यः सः पण्डितमन्यः इत्युक्ते एषः कुत्सितशब्दः। पण्डितमन्यः इत्युक्ते समीचीनः शब्दः नास्ति। तस्मात् आत्मानं पण्डितमन्याः केचन वृद्धावस्थायां यदा पितरः प्राप्नुवन्ति तदा तान् त्यक्त्वा पत्न्या सह देशान्तरं गत्वा वसति। अत्र किम् उक्तं पुत्रस्य लक्षणं? पुत्रः सुतः सर्वतः, पितॄन् यः पाति सर्वतः इति उक्तं। यः सर्वतः नाम वृद्धावस्थायां यदा सर्वाधिक आवश्यकता भवति तस्मिन् समये यदि त्यक्त्वा गच्छति तर्हि कथं सर्वतः पातुं शक्नोति सः? पाति इत्युक्ते पारक्षणे इति धातुः। अतः संस्कारः एतादृशः रामायणादीनाम् अध्ययनेन भवति। अतः अत्र संस्कृतम्। अपरः कश्चन विषयः, पापकर्म विषये कश्चन विशेषः, कश्चन श्लोकः अस्ति। पाप नाम किं? पापकर्म कीदृशं भवति तद्विषये उच्यते। कायेन कुरुते पापं मनसा संप्रधार्य तत् अनृतं जिह्वया चाह त्रिविधं कर्म पातकम्। नाम नरकं यत् नयति तत्तादृशं त्रिविधं कर्म अस्ति। प्रथमं मनसा चिन्तनं, मनसा चिन्तयेत्। द्वितीयं जिह्वया वदति, आदौ मनसा चिन्तनं भवति, भो अहं तत्र गृहे चौरकार्यं करोमि इति मनसा कश्चन चिन्तयति चोरः। अनन्तरं स्वमित्रं सः वदति, अरे तत्र तस्य गृहे बहु धनम् अस्ति, भरतमहोदयस्य गृहे तत्र एका बहु समीचीना कपाटिका अस्ति, तत्र तस्मिन् कोटिशः रूप्यकाणि एषः स्थापितवान् अस्ति, आगत्य गच्छामः वयं तत्र चौरकार्यं कुर्मः, ततः वयं कतिचन रूप्यकाणि आनयामः इति। जिह्वया कृतं कर्म द्वितीयं। प्रथमं चिन्तितं, द्वितीयं सौमित्राय तद् बोधितं, तृतीयं गत्वा धनमानीतम्। नाम पातकस्य आरम्भः तु अस्माकं चिन्तने एव जातः। भागवतादि बहुषु ग्रन्थेषु एतस्य विचारः तत्र तत्र दृश्यते। सर्वेषु अपि ग्रन्थेषु प्रायः एतद् अस्ति एव। मनसा वाचा कर्मणा त्रिविधं कर्म भवति, मानसिकं, वाचिकम्, अनन्तरं दैहिकम्। स एव विषयः अत्र रामायणे अपि प्रस्तुतः वर्तते। अतः संस्कारो नाम एतादृशः अपि संस्कारः। कश्चन
अस्माभिः मनसा यत् चिन्त्यते एषः एव विषयः भगवद्गीतायामपि सुष्ठु विचारितः। मम कृते बहुधा एतत् प्रोत्साहनं ददाति। कः विषयः सः इत्युक्ते ध्यायतो विषयान् पुंसः संगस्तेषूपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति। अतः कस्यापि दुष्कर्मस्य आरम्भः हृदयादेव भवति, मनसा एव भवति, मनसि एव भवति। यदि अस्माकं मनसि यः भावः उद्भूतः तस्य शमनं तत्रैव यदि वयं कुर्मः तर्हि तेन किं भवति? तद् वाचिकं कायिकं च भवितुं नार्हति। तस्मात् एकविधं पापकर्म कृतं चेत् अस्तु, तस्य कथञ्चित् शान्तिः भवितुम् अर्हति, परन्तु त्रिविधमपि यत्र यदि अस्माभिः कृतं तर्हि तस्य पापकर्मणः शान्तिः तु सर्वथा असम्भवनीया। अतः रामायणम् अध्येतव्यं, रामादिवत् वर्तितव्यं न च रावणात् इति कश्चन संस्कारः इति संस्कृतम्। इतोपि कश्चन विषयः, परोपदेशे पाण्डित्यम् इति तु बहुधा श्रूयते। नाम अन्येषाम् उपदेशे पाण्डित्यं बहुनां भवति मादृशाणां। तत्रैव कश्चन विषयः उच्यते, सुलभा पुरुषा राजन् सततं प्रियवादिनः। रामायणस्य एषः श्लोकः, एषः अपि सुलभा पुरुषा राजन् सततं प्रियवादिनः। प्रियवादिनः जनाः तु सुलभाः, बहवः लभ्यन्ते। सर्वेपि वीणाजी इति आगत्य रोहित महोदय नमस्कारः, भवान् सम्यक् अस्ति, कुशली अस्ति वा इति सर्वं प्रीत्या सर्वे भाषन्ते। परन्तु अपथ्यस्य च अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः। अप्रियस्य च पथ्यस्य, पथ्यं कोऽपि भोक्तुं न इच्छति। यदा वयं रुग्णाः भवामः तदा कथञ्चित् खादामः। प्रतिदिनं मुद्गदालं खादतु, खिचडी खादतु इति वदामः चेत् तत्र लवणमपि नास्ति, मरीचिका अपि नास्ति, दधि नास्ति, घृतं नास्ति, किमपि नास्ति। अतः अप्रियस्य च पथ्यस्य तादृशं कोऽपि न इच्छति। वक्ता श्रोता च दुर्लभः। एतादृश संस्काराः रामायणे विद्यन्ते। अतः रामायणे संस्कृतम् इति विषयः। अपरः कश्चन विषयः, संस्कृतभाषा लोकभाषा आसीत्। वीणाजी महोदय एकवारं पुनः वदति वा? किं श्लोकं? अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः इति एकः सम्पूर्णे न गन्तव्यम्। सुलभा पुरुषा राजन् सततं प्रियवादिनः अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः। अर्थः किल वक्तव्यः एतस्य? आमां महोदय, प्रियवाक्यानि प्रियं वदतु, एतत् सर्वं अयो नास्ति। अस्तु अस्तु वदिष्यामि। अपत्यस्य एतत् सर्वे कथं भवति इति इत्युक्ते इदानीं रुग्णाः यदि वयं भवामः, कथञ्चित् गञ्जि खादामः, प्रतिदिनं गञ्जि भोक्तुं शक्यते वा? डेली प्रतिदिनं गञ्जि एव खादतु इति कोऽपि वदति चेत् शक्यते वा? उत्तरभारते मुद्गदालः भवति, अनन्तरं खिचडी भवति। खिचडी मध्ये किं भवति? लवणमपि बहु न्यूनं भवति, मरीचिका अपि किञ्चित् भवति, तदपि किञ्चित् लिक्विड् भवति। दृष्ट्वा एव, नाम यदा वयं स्वस्थाः भवामः तद् दृष्ट्वा एव मास्तु मम बुभुक्षा नास्ति इति परिस्थितिः भवति। तादृशं नाम पथ्यं तथा, यद्वयं रोगे यद्वयं खादामः, परन्तु सर्वदा तद् भोक्तुं न शक्यते। एवमेव अप्रियस्य च पथ्यस्य,
अप्रियं अप्रियशब्दस्य अत्र कः अर्थः इत्युक्ते मनसः कृते तत् अप्रियमिति भाति, यद्यपि तद् योग्यं भवति। इदानीं कश्चन मम कृते वदति, भो रोहित, भवान् संस्कृतं सम्यक् वदति, तथापि भवतः शास्त्रे गतिः नास्ति भो। तद् मम कृते अप्रियं, यतोहि साक्षात् मम कृते कोऽपि उक्तवान्, भवान् शास्त्रे भवतः सम्यक् गतिः नास्ति इति। तद् मम कृते अप्रियं, मम कोपः भवति, किं भो, अहम् एतावन्तः छात्राः सन्ति मम, अहं सर्वेषां कृते पाठयामि, गर्वः अस्ति मम, अहङ्कारः अस्ति, किं भवान् शास्त्रे गतिः नास्ति इति वदति मम कृते इति चेत् तत्र अप्रियं तेन उक्तं, श्रोता अहं नासम् इति कारणेन मम कोपः आगतः। परन्तु यः अप्रियमपि श्रोतुम् इच्छति, यः अप्रियमपि श्रोतुं शक्नोति, तादृशाः जनाः न्यूनाः इत्यर्थः। अतः उक्तम् अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः। वक्ता अपि दुर्लभः, न वदति। इदानीं भरतजी मम कृते वदति, ए महोदय, भवान् शास्त्रं सम्यक् न पाठयति, छात्राणां कृते अ आ इ ई सम्यक् न पाठयति इति यदि मम कृते वदति, अहं त्यक्त्वा गच्छामि। किं भो, एकं तु अहं बालानां कृते पाठयन् अस्मि, अपरं भवान् मम कृते एव मम दोषारोपणं करोति चेत् अस्तु, अहं न पाठयामि, राम राम इत्युक्त्वा अहं गच्छामि। तस्मात् वक्ता अपि दुर्लभः, तस्मात् वक्ता श्रोता च दुर्लभः। भवतु कश्चन विषयः। अतः संस्कृतम् इत्युक्ते संस्कारः इति एषः अर्थः प्रतिपादितः। द्वितीयमस्ति संस्कृतं, रामायणे संस्कृतं। संस्कृतं नाम संस्कृतभाषा। भाषायाः विषये उक्तमेव अस्ति, भाष्यते अनया इति भाषा। अमरकोशेऽपि काचित् पङ्क्तिः श्रूयते, ब्राह्मी तु भारती भाषा गीर्वाग्वाणी सरस्वती इति। ब्राह्मी तु भारती भाषा, गीः वाक् वाणी सरस्वती। सरस्वती इत्यपि नाम अस्ति भाषायाः। गीः इत्यपि नाम, गीर्वाक् वाणी इत्यपि नाम, भारती इत्यपि नाम भाषायाः। तर्हि एतादृशी अस्माकं भाषा कथं रामायणे संस्कृतम् आसीत्, रामायणकाले किं संस्कृतम् आसीत् वा, प्रमाणं किमपि अस्ति वा? इदानीं वयं बहुधा वदामः प्राचीनकाले संस्कृतम् आसीत्, अस्माकं पूर्वजाः इदानीन्तनकाले मास्तु, किञ्चित् 500 इयर्स् बिफोर् अथवा तस्मात् पूर्वं यदा मुगलाः भारते न आगतवन्तः, तस्मात् पूर्वतनकाले महाभारतकाले अथवा रामायणकाले यदा वयं पश्यामः, किं तस्मिन् समये संस्कृतम् आसीत् वा व्यवहारे इति चेत् आसीत्। किं प्रमाणम् इति चेत् रामायणस्य किष्किन्धाकाण्डस्य 3 सर्गं वयं द्रष्टुं शक्नुमः। रामायणे संस्कृतम् आसीत्। रामायणकाले न केवलं मनुष्याः अपि तु वानरजाति मध्ये ये आसन्, ते अपि संस्कृतं वदन्ति स्म। वानर इत्युक्ते अत्र शब्दः विकल्पेन नरः, कश्चन जातिविशेषः इति केचन वदन्ति, वानराः इति केचन वदन्ति। वानर इति साक्षात् वानर शब्दस्य प्रयोगम् अहम् अत्र न वदामि। वानर इत्युक्ते कश्चन जातिसमूहः। इदानीं यथा किं ट्रैबल्स् इति भवन्ति किल, तादृशमेव वानर इति कश्चन जातिसमूहः आसीत् इति बहुधा इदानीं बहुभिः एतत् नाम उक्तमस्ति, बहुभिः एतस्य नाम निश्चितमपि कृता अस्ति। आञ्जनेयः मङ्की इति न आसीत्, वानरसमूहः कश्चन, वानरजाति। यथा ब्राह्मणक्षत्रियवैश्यशूद्राः इदानीन्तनकाले सन्ति, तस्मिन्नेव समये तस्मिन् समये वानरजातिः, वानरसमूहः कश्चन आसीत् इति। अतः किष्किन्धाकाण्डे वयं द्रष्टुं शक्नुमः। किष्किन्धाकाण्डस्य कथा कथम् आरभ्यते इत्युक्ते, सीतायाः हरणं जातमस्ति। श्रीरामः लक्ष्मणेन सह सर्वत्र अरण्ये अटन् अस्ति। जटायुवधः जातः, जटायुना सह संवादः जातः। तत्र संवादे जाते श्रीरामः वदति, पृच्छति, क्व मे सीता
केन मे सीता अपहरिता इति अत्यन्तविलापं करोति। तत्सर्वं दृष्ट्वा पश्चात् दक्षिणदेशं सः गतः, दुष्टराक्षसः रावणः गतः इति दक्षिण दिशं रावणं रामं लक्ष्मणं च प्रेषयति। तस्मिन् समये पंपा तीरः कश्चन अस्ति, तत्र एतौ प्राप्नुतः रामलक्ष्मणौ। इदानीं सुग्रीवः तस्मिन् तत्र वने तस्मिन् समये वसति। बाली तस्य शत्रुः आसीत्। बालिः कदाचित् मां न मारयेत् इति कारणेन रामलक्ष्मणौ नाम वनवासी वेषरूपेण अत्र धृता आगतवन्तौ। एते वालिनः एव मित्राणि इति उक्त्वा आञ्जनेयं प्रेषयति सुग्रीवः। एकवारं तत्र गत्वा आगच्छतु, ते के सन्ति, तेषां परिचयः कः, कथं ते नाम अत्र आगताः, किमर्थं वा अत्र आगताः इति सर्वं पृष्ट्वा भवान् कृपया मम कृते सूचयतु इति तत्र ते सः सुग्रीवः आञ्जनेयं प्रेषयति। तदा आञ्जनेयः तत्र आगच्छति। आञ्जनेयः कतिचन श्लोकान् अत्र नाम कथं सः विनीतभावेन वदति तदस्ति। ततश्च हनुमान्वाच श्लक्ष्ण्या सुमनोज्ञया विनीतवदुपागम्य राघवौ प्रणिपत्य च आबभाषे च तौ वीरौ यथावत् प्रशंस च संपूज्य विधिवद्वीरौ हनुमद्वानरोत्तमः। अर्थात् आबभाषे च तौ वीरौ यथावत् प्रशंस च इत्युक्ते सम्भाषणस्य शैली का भवति। प्रथमं यदा वयं कमपि मिलामः, हरि ओं नमस्कारः, मम नाम रोहितः, अहम् एवं कार्यं करोमि तत् इति न। प्रथमं नमस्कारः महोदय, भवान् तु द्रष्टुं बहु समीचीनः दृश्यते, भवतः काया अत्यन्त रमणीया अस्ति, भवतः धनुषः अत्यन्त सुवर्णमयः अस्ति, अत्यन्त पराक्रमी शरीरं भवतः अस्ति, भवतौ तु देवस्वरूपौ इव अस्मिन् अरण्ये अस्माकं कृते मम कृते भासते इति आञ्जनेयः तत्र आरब्धवान् सम्भाषणं। संपूज्य विधिवद्वीरौ, संपूज्य अर्थात् समीचीनं तेषां पूजां कृत्वा। पूजा इत्युक्ते कोऽपि अस्माकं गृहं यदि आगच्छति तर्हि वाचा अपि पूजा भवितुमर्हति। कुशलप्रश्नः, किमपि आवश्यकं वा इत्यादि प्रश्नाः तदपि पूजारूपेण एव सम्भवन्ति। अनन्तरम् उवाच कामतो वाक्यं मृदु सत्यपराक्रमौ राजर्षिर्देवप्रतिमौ तापसौ संशतव्रतौ। एवमेव देशं कथमिमं प्राप्तौ भवन्तौ वरवर्णिनौ त्रासयन्तौ मृगगणान् अन्यांश वनचारिणः इति एतत् सर्वमपि आञ्जनेयः तत्र रामलक्ष्मणाभ्यां कृते वदति। भवतु अत्र संस्कृतं कुत्र अस्ति भो, अत्र किं प्रमाणं रामायणे संस्कृतम् आसीदिति इति भवतां मनसि इदानीं प्रश्नः भवति। एतावन्तः श्लोकाः भवता पठिताः, परन्तु संस्कृतं कुत्र अस्ति भरतजी चिन्तयति। रामायणे संस्कृतं कुत्र, विषयः यः भवता उक्तः आसीत् सः कुत्र अस्ति, तावता किमपि न उक्तं तद्विषये इति चेत् यदा आञ्जनेयः सम्पूर्णं वृत्तान्तं पृच्छति, अनन्तरम् अन्ते च सुग्रीवनामकः कश्चन मम स्वामी अत्र वसति, वालिना सह बहुधा नाम तस्य शत्रुः सः वर्तते, अतः सः अस्मिन् नगरे वसति, अहं तस्य दूतः इति यदा सः आञ्जनेयः एतावत् उक्त्वा तूष्णीं भवति, तदा भगवान् श्रीरामः लक्ष्मणं वदति एतस्य कृते उत्तरं ददातु, किं वयम् अत्र आगताः, किमर्थं वा आगताः इति सर्वं। परन्तु तस्मात् पूर्वं लक्ष्मणस्य कतिचन वाक्यानि अस्माभिः श्रोतव्यानि। तानि कानि? अत्र अस्ति रामायणकाले संस्कृतम् आसीत् इति विषयः। कः सः श्लोकः इत्युक्ते नानृग्वेदविनीतस्य नायजुर्वेदधारिणः न असामवेदविदुषः शक्यमेवं विभाषितुम् इत्युक्ते
यः ऋग्वेदस्य अध्ययनं न कृतवान्, यः कदापि यजुर्वेदं न पठितवान्, यः सामवेदं कदापि न श्रुतवान्, तत्तादृशस्य एतादृशं मृदुसम्भाषणं भवितुम् एव न अर्हति इति एतस्य श्लोकस्य अर्थः। द्वितीयः श्लोकः। नूनं व्याकरणं कृत्स्नम् अनेन बहुधा श्रुतं बहु व्याहरतानेन न किञ्चिदपभाषितम्। नूनं व्याकरणं कृत्स्नम्, नूनम अर्थात अवश्यम, अवश्यम कृत्स्नम अर्थात संपूर्णं व्याकरणम् एतेन बहुवारं श्रुतमस्ति, बहुवारं पठितमस्ति। संस्कृतभाषायाः विषये एषः विचारः जायमानः अस्ति। नूनं व्याकरणं कृत्स्नम् अनेन बहुधा श्रुतं बहुव्याहरतानेन एतावदेशः उक्तवान् न किञ्चित् अपभाषितं, किञ्चिदपि अपभाषणं न कृतवान्। अपभाषण शब्दस्य कः अर्थः? अशुद्धं सम्भाषणम् इति केवलं न। वन्दनाजी किमिति? अच्छा कृपया एतत् वन्दनाजी। अशिष्ट सम्भाषणं न कृतं, परन्तु अपभाषण शब्दस्य इतोपि अर्थः तत्र अशुद्धम् इत्यपि अर्थः तत्र भवति। महाभाष्ये कश्चन किञ्चित् प्रकरणमस्ति, तत्र उच्यते एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके च कामधुग् भवति इति। कश्चन पूर्वमपि एषा उक्तिः मया उक्ता इति अहं चिन्तयामि। नाम एकं शब्दमपि यदि वयं सम्यक् विचार्य तस्य प्रयोगं कर्तुं शक्नुमः तर्हि तत् स्वर्गे लोके च कामधुग् भवति, योग्यं भवति। अतः अत्र उच्यते तेन न किञ्चित् अपभाषितं, किमपि अपभाषणं न कृतं। व्याकरणरीत्या प्रत्येकमपि शब्दः समीचीनतया तेन उक्तम्। इतोपि एकं विषयम् अग्रे लक्ष्मणः वदति, किं वदति? नमुखे नेत्रयोश्चापि ललाटे च भ्रुवोस्तथा अन्येष्वपि च सर्वेषु दोषः संविदितः क्वचित्। वयं यदा सम्भाषणं कुर्मः अस्माकं इत्यादि शब्दाः श्रूयन्ते सम्भाषणे। नेत्राणि कदाचित् उपरि गच्छन्ति, कदाचित् अधः गच्छन्ति, कदाचित् भ्रमणं कुर्वन्ति, भरतनाट्यं भवति नेत्रयोः सम्भाषणसमये। अत्र किम् उक्तं? नमुखे नेत्रयोश्चापि ललाटे च भ्रुवोस्तथा। मुखे, ललाटे, नेत्रयोः, भ्रुवि किमपि स्पन्दनमात्रमपि न दृष्टम्। किञ्चिदपि स्पन्दनं नास्ति साक्षात्। नाम यद्विषयं, नाम स्पन्दनं कुत्र भवति? यदा संशयः भवति अस्माकं मनसि, अथवा यदा वयं किमपि असत्यं वदामः तदा एवं भरतनाट्यं कुर्मः नेत्रयोः। यदा विश्वासेन यदि किमपि स्पष्टतया वदामः तर्हि प्रत्यक्षं तं मनुष्यं वयं दृष्ट्वा नेत्रयोः नेत्रं स्थापयित्वा सम्भाषणं कुर्मः। अत्रैव तथा अन्येष्वपि च सर्वेषु दोषः संविदितः क्वचित्। अग्रे अविस्तरम् असन्दिग्धम् अविलम्बितम् अव्यथम् उरस्थं कंठगं वाक्यं वर्तते मध्यमस्वरम्। अविस्तम् अविस्तरम्, विस्तारः अपि न कृतः। इदानीम् अस्माकं कृते किं भवति? प्रयतते इति शब्दं यदि वयं न जानीमः तर्हि किं कुर्मः? अहं प्रयते इति न जानीमः कथं वक्तव्यम् इत्युक्ते अहं प्रयत्नं करोमि इति कथञ्चित् मार्गान्तरेण स्वीकुर्मः। तथा नास्ति। यस्य शब्दस्य कृते यः अर्थः अस्ति, नाम यस्य अर्थस्य कृते यस्य शब्दस्य प्रयोगः कर्तव्यः, तस्य अर्थस्य कृते स एव शब्दः तत्र प्रयुक्तः। एवं नास्ति यत् अस्तु नाम किं भवति, एतद् मौस् अस्ति, मौस् इत्युक्ते मूषकः कश्चन वदति, आखु इति कश्चन वदति, किमपि किमपि उक्त्वा हा अस्तु भवतु, किन्तु कथञ्चित् कार्यं साधनीयम् इति परिस्थितिः न। यस्य शब्दस्य कृते यः अर्थः अस्ति तस्य अर्थस्य कृते स एव शब्दः प्रयुक्तः। एवञ्च उरस्थं कंठगं वाक्यं वर्तते मध्यमस्वरम्।
सम्भाषणं कथं बहु उच्चैः भाषमाणः अस्ति इति नास्ति, अथवा बहु मन्दं भाषमाणः अस्ति इति न, मध्यमस्वरः अस्ति, मृदुस्वरः, कर्णयोः रक्तं न पतेत्, तादृशं सम्भाषणं आञ्जनेयः कृतवान् इति लक्ष्मणः वदति। एवञ्च संस्कारक्रम्य सम्पन्नाम् अद्भुताम् अविलम्बिताम् उच्चारयति कल्याणीं वाचं हृदयहर्षिणीं, हृदयहर्षिणीं वाचम् उच्चारयति, हृदयं हर्षयति नाम आनन्दः भवति, तादृशं वाचम् एषः वदति। अनन्तरं संस्कारक्रम्य सम्पन्नाम्, संस्कारक्रम्यः नाम व्याकरणरीत्या नियमानुकूलं यत् सम्भाषणं क्रियते तत् संस्कार संपन्न इत्युच्यते। संस्कार संपन्न शब्दस्य कः अर्थः इत्युक्ते व्याकरण नियमानुसारं शब्दानां प्रयोगः। इदानीं रामशब्दस्य प्रयोगं यदि वयं कुर्मः, रामशब्दस्य कः अर्थः? भगवान् श्रीरामः इत्येव अर्थः किल। रामशब्दस्य कः अर्थः? मर्यादा पुरुषोत्तम रामः इत्येव किल। रामशब्दस्य यदि व्याकरणरीत्यापि वयम् अर्थं पश्यामः तर्हि रमन्ते योगिनः अस्मिन् इति रामः, यत्र योगिनः सञ्चारं कुर्वन्ति, नाम यस्य हृदये अत्यन्तं योगिनः सर्वदा योगिनां विचाराः एव सर्वदा प्रचलन्ति, तत्तादृशस्य नाम रामः। एवमेव छात्रशब्दस्य कः अर्थः? छात्रे स्टूडेंट, किं छात्र, अहं छात्रः, स्टूडेंट खलु। छत्रवद् आच्छादयति गुरुदोषान् यः सः छात्रः। वृष्टिकाले यथा छत्रम् अस्मान् रक्षति जलतः, तथैव यः छात्रः अस्ति सः छत्रम् इव गुरुदोषान्, दोषाः सर्वत्र भवन्ति, गुरुदोषान् छत्र इव आच्छादयति, अन्ये जनाः न पश्येयुः मम गुरोः दोषान् इति सः छात्रः। किं नाम? विद्यार्थी शब्दस्य कः अर्थः? विद्या एव अर्थम् अस्य इति विद्यार्थी। अर्थं नाम प्रयोजनं, विद्या एव प्रयोजनं यस्य। इदानीं वयं विद्यार्थी वा, अहं विद्यार्थी वा, शिष्यः इत्युक्ते एवमेव अन्तेवासी इति शब्दः शिष्यस्य कृते एव भवति। अन्तेवासी शब्दः, अन्तेवासी शब्दस्य कः अर्थः? अन्तः नाम समीपं, वसति गुरोः, गुरोः समीपम् उषित्वा यः अध्ययनं करोति सः अन्तेवासी इत्युच्यते। तर्हि वयं छात्राः वा, शिष्याः वा, विद्यार्थिनः वा, अन्तेवासिनः वा अथवा स्टूडेंट वा इति अस्माभिः विचारणीयम्। एतादृशविषयाः सन्ति रामायणे। रामायणकाले संस्कृतम् आसीत्, एतदेव अत्र प्रमाणम्। बहुविधानि अन्यानि अपि प्रमाणानि रामायणे अन्वेषणीयानि। यदा शबरी मेलनं भवति, राम-शबरी मेलनं भवति, तस्मिन् समये अपि एका कथा नाम भवति, उच्छिष्टं रामः उच्छिष्टं तत् खादितवान् फलम् इति। रामायणे कुत्रापि नास्ति। उच्छिष्टं खादितम् इति कुत्रापि नास्ति रामायणे। बहुधा अन्वेषितं, रामचरितमानसे अन्वेषितं, वाल्मीकिये रामायणे अन्वेषितं, भिन्न भिन्न रामायणानि सन्ति, सर्वत्र अन्वेषितं, कुत्रापि नास्ति। किमस्ति? फलपूजाभिः पत्रपुष्पादिभिः सम्पूजितः इति तत्र प्रयोगः अस्ति। पत्रपुष्पादिभिः फलादिभिः सम्पूजितः रामः इति अस्ति, परन्तु उच्छिष्टं खादितम् इति कुत्रापि नास्ति। भगवद्गीतायाम् अस्ति उच्छिष्टं तामसप्रियं, किं श्रीरामः तामसः वा? तर्हि यदि उच्छिष्टं भुक्तं सन्दर्भानुसारं यत् भवतु। कश्चन विषयः रामायणस्य आसीत्।
संस्कृतभाषा लोकभाषा आसीत् इति रामायणेन प्रसिद्ध नाम पूर्णतया प्रतिष्ठां कृतम्। एवमेव महाभाष्ये बहुविधाः विचाराः एतादृशाः भवन्ति। महाभाष्येपि बहवः विषयाः तादृशाः सन्ति यत्र अस्माभिः ज्ञातुं शक्यते संस्कृतभाषा लोकभाषा आसीत्। स च कः विषयः इत्युक्ते षष्ठीस्थाने योगा इति सूत्रविषये काचित् पङ्क्तिः भवति। लौकिकदृष्टान्तं कश्चन प्रदर्शयति। तद्यथा लोके कञ्चित् पृच्छति ग्रामान्तरं गमिष्यामि पन्थानं मे भवान् उपदिशतु इति। नाम ग्रामान्तरम् अहं गन्तुम् इच्छामि, भवान् मम कृते पन्थानं मार्गम् उपदिशतु इति। तर्हि सः किं वदति? स तस्मै आचष्टे अमुष्मिन् अवकाशे हस्तदक्षिणो ग्रहीतव्यः। इत्युक्ते अग्रे गच्छतु, अग्रे लेफ्ट् स्वीकरोतु, अनन्तरं रैट् स्वीकरोतु इत्यादि सर्वदा। परन्तु यदि साक्षात् मार्गः अस्ति तर्हि प्रश्नस्य अवकाशः एव नास्ति। नाम एतेन उदाहरणेन किं ज्ञातुं शक्यते? तस्मिन् काले संस्कृतव्यवहारः आसीत्, अत एव किल एतादृशानि लौकिक उदाहरणानि दत्तानि। यदि संस्कृतं तस्मिन् काले न भविष्यत् तर्हि लौकिकानि उदाहरणानि किमर्थं वा तैः सः अदास्यत्? एवमेव शाला समुदायो ग्रामः इति विषयः तत्र उच्यते। महाभाष्ये एषः पङ्क्तिः अपि अस्ति। ग्रामो नाम कः इत्युक्ते शाला समुदायो ग्रामः भवति चेत् एकस्मिन् एकशालो ग्रामः। यदि कस्मिन् एका एव शाला अस्ति तर्हि तत् एकशालो ग्रामः इत्यपि उच्यते। परन्तु यत्र भारतीयसंस्कृतिः एषा आसीत् प्राचीना। एवमेव इतोपि एकम् अत्यन्तं डौन् टु अर्थ एकम् उदाहरणमस्ति। ऋलुक् इति माहेश्वरसूत्रेषु द्वितीयं सूत्रमस्ति। अयुण् ऋलुक् एवं गयौच् इत्यादिषु अयुण् ऋलुक् इति द्वितीयं सूत्रमस्ति। तत्र ऋ अस्ति एवं लु अपि अस्ति। ऋलुक् इत्यत्र लकारः अपि अस्ति। किं प्रयोजनं लकारस्य? लोके व्यवहारः न दृश्यते कुत्रापि। लकारयुक्तं शब्दं कुत्रापि श्रुतं वा भवद्भिः? नास्ति। बहु न्यूनः प्रयोगः नास्ति एव। ऋषिः इति भवति, लिषिः इति भवति वा किमपि? नास्ति। तर्हि लिकारः किमर्थम् इति भाष्यकाराः पृच्छन्ति। नाम तत्र कोऽपि पूर्वपक्षं करोति, किमर्थं लकारः उपदेशः कर्तव्यः इति चेत् तत्र उच्यते काचित् ब्राह्मणी, ब्राह्मणी इति शब्दस्य प्रयोगः अत्र कृतः। काचित् ब्राह्मणी अस्ति, सा यदा सम्भाषणं करोति, इदानीं वयमपि यदा वदामः, लघुबालाः यदा वयं भवामः आसं, मम उदाहरणं वदामि। मम नाम रोहितः इति आसीत्, अस्ति, इदानीमपि अस्ति, आसीत्। अस्तु, मम नाम रोहितः अस्ति। बाल्ये मां कोऽपि पृच्छति स्म, भवतः नाम किम् इति। रकारम् अहं वक्तुं न शक्नोमि स्म, र स्थाने अहं ल वदामि स्म। तर्हि लोहित शर्मा इति मम नाम इति अहं वदामि स्म तदा। रकार रेफस्य स्थाने लकारं वदामि स्म। तथैव अत्रापि भाष्यकाराः वदन्ति अशक्त्या कयाचित् ब्राह्मण्या ऋतक इति प्रयोक्तव्ये लितक इति प्रयुक्तम्। अशक्त्या नाम शक्तिः नास्ति, नाम वक्तुं न शक्यते। बहवः भवन्ति तादृशाः, वक्तुं न शक्नुवन्ति, नाम ऋकारं वक्तुं न शक्नुवन्ति। ऋकारस्थाने यदि कोऽपि ऋकारं वदति तर्हि ब्राह्मणी लुतक इत्याह। अत्र ब्राह्मणी इ प्लस ऋ, अत्र अस्माकं कृते यणसन्धिः आवश्यकी। अतः ब्राह्मणी ब्राह्मण्य लुतक इत्याह इति शब्दं प्रयोक्तुम् अत्र यणसन्धिः भवेत् इत्येतदर्थम् अत्र लकारोपदेशः कृतः। भवतु, सः अन्यः विषयः। परन्तु एषः अपि विषयः अत्र अस्माकं पार्श्वे दृश्यते। संस्कृतं लोकभाषा अस्ति। भाष्यकाले महाभाष्यकारस्य कालः 200 AD इति उच्यते, सारी BC, 200 BC इति उच्यते। एवमेव इतोपि एकम् उदाहरणं महाभाष्यस्थमेव अस्ति। किं तदित्युक्ते
शब्दाः सन्ति, संस्कृतभाषायां बहवः शब्दाः सन्ति। इदानीम् एतदेकं शब्दं वयं स्वीकुर्मः। किम् एतत्? लेखनी। लिख्यते अनया इति लेखनी। अस्तु, लेखनी इति शब्दः अस्ति। किं कथं ज्ञातम् एतत् लेखनी इति शब्दः? कुत्रापि पठितवन्तः वा? नास्ति, लोकतः किल ज्ञातम्। लोकतः इत्युक्ते अहं पाठितवान्, भवद्भिः अवगतम्। एतत् पुस्तकं। कः कथं ज्ञातम् एतत् पुस्तकम् इति? लोकतः, व्यवहारतः खलु। तर्हि लोकतः एव सर्वेषां, भाष्यस्य पङ्क्तिः, लोकतः एव सर्वेषामपि शब्दानाम् अर्थनिर्णयः भवितुमर्हति। सर्वेषामपि शब्दानां सिद्धिः लोकतः एव भवति चेत् किमर्थं शास्त्रेण, शास्त्रं किमर्थं पठनीयं? वृथा शास्त्रं शिरोवेदना अस्ति। सर्वेषां शब्दानां वयं ज्ञानं लोकतः कर्तुं अत्र लोकतः इति वक्तव्यस्य कः किम् आशयः कः इत्युक्ते लोकभाषा आसीत् इत्येव अर्थेन एतद् उक्तमस्ति। यदि लोकभाषा संस्कृतं न भविष्यत् तर्हि लोकतः शब्दानां निष्पत्तिः भवितुमर्हति इति वक्तुमेव न शक्यते स्म। इदानीं किमपि अहं पृच्छामि, पेन् इत्युक्ते चैनीस् मध्ये किम्? किं भवति न जानामि। लोके भाषा एव नास्ति सा। अहं चैनीस् उदाहरणं किमपि भाष्ये, इदानीं महाभाष्ये कुत्रापि चैनीस् उदाहरणं नास्ति, जपनीस् उदाहरणं नास्ति। किमर्थं नास्ति? भारते संस्कृतम् आसीत्, ततः संस्कृत उदाहरणानि सन्ति। यदि चैनीस् अभविष्यत् तर्हि चैनीस् उदाहरणानि अपि भविष्यन्ति। अतः लोकतः एव सर्वेषां शब्दानाम् अर्थनिर्णयः सम्भवति चेत् शास्त्रेण किं क्रियते इति प्रश्नः। तदा उत्तरं तत्र भवति, यद्यपि लोकतः सर्वेषां शब्दानाम् अर्थनिष्पत्तिः भवति, तथापि लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः क्रियते। धर्मसम्पादनार्थं शास्त्रमध्ये धर्मसम्पादनम्, अस्माकं शास्त्राणाम् अध्ययनं केवलं ज्ञानवर्धनार्थं नास्ति, व्यवहारार्थं नास्ति। इदानीं यः सैन्टिस्ट् भवति, यः नासा मध्ये कार्यं करोति, सम्यक् धनम् अर्जयति इत्युक्ते तत् केवलं सः कार्यं करोति। संस्कृतं शास्त्राणाम् अध्ययनं किमर्थम् इत्युक्ते धर्मनियमः। अस्माकं शास्त्राणि धर्म अपि स्वीकृत्य अग्रे गच्छन्ति, न केवलं ज्ञानं। प्रत्येकं ग्रन्थस्य अध्ययनेन अस्माकं धर्मनियमः, स्वर्गः, अनन्तरं सर्वम् एतस्य सिद्धिः अवश्यं भवत्येव इति सर्वदा उच्यते। अतः लोकभाषा संस्कृतम् आसीत्। भाष्यस्य इतोपि एकम् उदाहरणं वदामि। तत्तु इतोपि समीचीनतया रिलेट् कर्तुं शक्यते। भाष्यकारः स्वयं तत्र वदति, सौराष्ट्र इत्युक्ते इदानीं गुजरात् प्रदेशः। तत्र गच्छति इत्यस्य अर्थे न काम्बोजप्रदेशः अस्ति। काम्बोजप्रदेशे गच्छति इत्यस्य अर्थे शवतिः इति प्रयोगं कुर्वन्ति। गच्छति इत्यस्य अर्थे शवति इति प्रयोगं कुर्वन्ति। सौराष्ट्रे तदर्थे हम्मति इति प्रयोगं कुर्वन्ति। रंहति इति प्राच्ये मध्यमेषु, नाम पश्चिम भागे रंहति इति प्रयोगं कुर्वन्ति तस्मिन् अर्थे। एवमेव दातिः लवनार्थे, कटिंग इत्यस्मिन् अर्थे दातिः इति प्रयोगः अस्ति पूर्वस्मिन् भागे, नाम भारतस्य ईस्ट् भागः यः अस्ति। एवमेव उदीच्य भागे, उदीच्यं नाम उत्तरभागे, तदेव दात्रम् इति प्रयुञ्जन्ते जनाः। एतानि उदाहरणानि भाष्यकारैः तस्मिन् समये लिखितानि इत्युक्ते एतेन किं ज्ञायते? संस्कृतं लोकभाषा आसीत् इत्येव ज्ञायते। अन्ते एकं श्लोकं वदामि। एवं परिहासात्मकः अपि सः श्लोकः भवितुमर्हति, परिहासः अपि अस्ति, अनन्तरं सत्यमपि तत्र अस्ति। राजस्थानप्रदेशं यदि भवन्तः गतवन्तः अथवा तत्रत्यानां जनैः सह भवतां यदि परिचयः अस्ति
तर्हि तत्र वयं शृणुमः राजस्थाने अथवा गुजरात् प्रदेशे तत्र किं भवति, तदर्थम् एकः श्लोकः अस्ति, तत्र ते श इति वक्तुं न शक्नुवन्ति, शकारस्य स्थाने हकारम् इति वदन्ति, राजस्थाने अस्ति। तत्र कश्चन श्लोकः प्रसिद्धः अस्ति, आशीर्वादो न स्वीकर्तव्यः मरुस्थलनिवासिनाम्। कदापि आशीर्वादः न स्वीकर्तव्यः यः मरुस्थलनिवासी अस्ति। किमर्थम्? शतायुरिति वक्तव्ये हतायुरिति कथ्यते। शतायु भव इति शकारस्थाने हतायु इति वदेत् कदाचित्। हतायुः इत्युक्ते आयुः नष्टा भवेत् इत्यर्थः। तस्मात् आशीर्वादो नाम एषः परिहासः यद्यपि अस्ति, परन्तु तथापि एतादृशानि वाक्यानि, एतादृशानि नाम एतादृशश्लोकाः प्रमाणभूताः सन्ति अस्माकं, यत् प्राचीनभारते संस्कृतम् आसीत्, अस्माकं भाषा संस्कृतम् आसीत्, अस्माकं सर्वविधमपि व्यवहारः संस्कृते आसीत्। यदि आसीत् तर्हि इदानीमपि भवितुमर्हति। दुग्धमस्ति, दुग्धेन एव दधि निर्मातुं शक्यते। किमर्थं? दुग्धे दधि अस्ति इति कारणेन दधि भवति। जलेन दधि निर्माणं शक्यते वा? न शक्यते। नाम यत्र तस्य अंशः अस्ति, पूर्वम् आसीत्, तेनेव विपरिणामः सम्भवति, तत्रैव विपरिणामः सम्भवति। अत्र संस्कृतम् आसीत्, अतः इदानीमपि भवितुमर्हति। अस्माकम् उद्देश्यं किम् अस्ति, अस्माकं लक्ष्यं किम् अस्ति, अस्माभिः संस्कृतभाषायाः व्यवहारः कर्तव्यः। भाषा इति या अस्ति, भाषात्वं रक्षणीयम्। काव्यत्वम् अथवा लेखनत्वं न, आदौ भाषात्वं रक्षणीयम्। भाषात्वं कथं रक्षितं भवति? भाषणेन, सम्भाषणेन। बहवः विषयाः इतोपि अत्र विचारणीयाः वर्तन्ते। बहुविधाः परिष्काराः, बहुविधं शोधम् अत्र अस्माभिः कर्तव्यमस्ति। सर्वस्यापि शोधविषयस्य बहवः विषयाः अस्माभिः सम्पादनीयाः। तच्च कालान्तरेण पुनः पुनः अस्माभिः विचार्यते एव। अधुना तावत् सर्वेपि जागरणं कुर्वन्तु। समाप्तं। सुप्रभातं सर्वेभ्यः। इदानीम् एतावत् उक्त्वा मम कृते समयं कल्पितवद्भ्यः केसी शिक्षा प्रमुखेभ्यः महोदयेभ्यः, भरतचन्द्र महोदयेभ्यः मम कृतज्ञताः, मम धन्यवादाः। तेन सहैव अत्र ये श्रोतृगणः उपस्थितः अस्ति, सर्वेपि श्रोतारः उपस्थिताः, ये अत्यन्तं सुष्ठुतया व्याख्यानं श्रुतवन्तः, निद्रितवन्तः चेदपि चिन्ता नास्ति। उत्तरायाः गर्भे अभिमन्युः आसीत्, तथापि सः चक्रव्यूहभेदनं पठितवान्। तस्मात् एकवारम् अस्माभिः श्रुतं चेदपि तत् प्रयोजनहीनम् इति तु न चिन्तनीयम्। वदनेन यावत् प्रयोजनम् अस्ति, यावत् पुण्यम् अस्ति, श्रवणेनापि तावदेव पुण्यम् अस्ति। तस्मात् भवद्भिः अपि पुण्यं सम्पादितम् अस्ति इति भवतां कृते हार्दाः शुभाशयाः। सर्वेपि आन्तम् अत्र स्थिताः इति मम गौरवं रक्षितवन्तः। भवतां सर्वेषामपि हार्दम् अहं धन्यवादं समर्पयित्वा मत्कर्मणः अत्रैव विरमामि। पुनः पुनः संस्कृतं वयम् अवश्यम् अधीयामहे। सर्वदा अस्माकं भाषा संस्कृता भवेत्, संस्कारयुक्ता अपि भवेत्, अनन्तरं संस्कृतभाषा अपि भवेत् इत्युक्त्वा अत्रैव विरमामि। मामकीनं गिरं। धन्यवादाः। जयतु संस्कृतं, जयतु भारत। धन्यवादाः। हरे कृष्ण। धन्यवादाः आचार्य महोदय। बहु परिहासयुक्त प्रवचनम् आसीत् अद्य,
परिहास्यं तथैव गम्भीरविषयमपि तद् सर्वं प्रयुज्य अस्माकं कृते बहु सरलरीत्या भवान् उक्तवान्। एतद् विषये रामायणे कथं महाभाष्ये कथं संस्कृतं सर्वेषां कृते लोकभाषा आसीत् पूर्वम् इति विषयेन बहु सम्यक् रीत्या उक्तवान्। अहम् इदानीं यदि वीणा माताजी इच्छति कर्तुं शक्यति चेत् किञ्चित् सारांशरूपेण यद् महोदयेन यदुक्तं तत् सर्वं सारांशरूपेण वक्तुम् इच्छति चेत् समीचीनमेव, बहु समीचीनं। कृपया अग्रे सरन्तु। आम्, मूक अस्ति। इदानीं अस्तु महोदय, धन्यवादः। एकः कुतूहलकारी विषयस्य अद्यतनदिवसे श्री रोहित शर्मा महोदय स्पष्टरूपेण उक्तवान्। एतत् विषये अहं सारांशं वक्तुं प्रयते। क्षम्यतां महोदय, यदि कोऽपि दोषः भवति चेत्। वयं न आञ्जनेय। आमां महोदय। संस्कृतभाषा लौकिकभाषा आसीत् इति भिन्नभिन्नशास्त्रेषु अपि संस्कृतभाषा कथं प्रचलितम् इति विषयस्य अपि बहु सुन्दररूपे निरूपितवान् महोदयः। संस्कृत मृतभाषा इति अपि एकः वाक्य अपि अस्ति, परन्तु कथम् एतत् संस्कृतभाषा मृतभाषा न, परन्तु भाषा एव इति सुसंस्कृत इति यदि कोऽपि यदि सुसंस्कृतः भवति तर्हि भाषा इति वक्तुं शक्यते इति विषयस्य अपि बहु सरलरूपेण उक्तवान्, उदाहरणम् अपि दत्तवान्। सम्भाषणयोग्य इति वदन्ति भाषा इत्युक्ते। तथैव भारतस्य प्रतिष्ठा द्वयम् अस्ति इति विषयस्य अपि एषः महाभागः उक्तवान्। संस्कृतः संस्कृतिम् आश्रितः इति अपि, सम्यक् कृतम् इति संस्कृतं। यदि कोऽपि संस्कारयुक्तेन किमपि करोति चेत् संस्कृति इति वक्तुं शक्यते इति। तथैव रामस्य संस्कृतिः अपि बहु सुन्दररूपेण उक्तवान् महाभागः। किञ्चित् एकः मुख्य सारांशं स्वीकृत्य वदामि। तथैव पुत्र इति किं वक्तुं शक्यते, किं वयं पुत्र इति अर्थः कः इति अपि सः उक्तवान्। पुत्रः प्रोक्तः पितॄन् प्रति सर्वत्र इति। यदि पुत्रः पितॄन् सर्वत्र सदा प्रतिदिनं सर्वसमयं यदि प्रोक्षणं करोति चेत् पुत्र इति वक्तुं शक्यते इति अपि। तथैव भागवत विचारस्य अपि उक्तिं स्वीकृत्य सुष्ठुरूपेण उक्तवान् महाभागः। संस्कृतभाषस्य महात्म्य किं वर्तते इति। परोपदेशे पाण्डित्यम् इति विषयस्य अपि बहु सुन्दररूपेण परिहासरूपेण उक्तवान् महाभागः। बहु सुन्दरम् आसीत्। तथा रामायण संस्कृतभाषा कथम् आसीत् इति विचारस्य सरस्वती नामं स्वीकृत्य भाषा कृते सरस्वती, ब्राह्मी, गीर्वाण इति बहूनि नामानि सन्ति इति उक्तवान्। रामायण संस्कृतभाषा इति एकः स्वीकृत्य किष्किन्धाकाण्डस्य 3 अध्यायस्य वयं द्रष्टुं शक्यते। वानरः जाति मध्ये ये वासन् ते अपि संस्कृते संवादं करोति स्म इति विचारः अपि बहु सुन्दरेण उक्तवान् महाभागः। भरतचन्द्र महाभागस्य अहं निवेदनं करोमि, अग्रिमविचारं भवान् एव करोतु इति। एवं वा? आमां। ते बहु सुन्दररीत्या
सम्भाषणं कुर्वन्ती आसीत् तथा पूर्वमेव यद् यदा ते अर्थात् वानरजाति अपि यदा ते वदन्ति तदा भरतचन्द्रनाट्य भरतचन्द्रनाट्य वा भरतनाट्यं वा न कुर्वन्ति स्म सम्यक् रीतेन व्याकरणसम्बद्ध साधुवाक्येन ते सम्भाषणं कुर्वन्ति स्म तदपि वयं ज्ञातुं शक्यते रामायणे रामायणकाले एव तत्र प्रमाणं स्वीकर्तुं शक्यते अर्थात् नाम संस्कृतं मृतभाषा इति बहु अर्थात् खण्डनीयः अस्ति किमर्थम् इत्युक्ते रामायणकाले एव तत्सर्वं संस्कृत सर्वत्र आसीत् तत्तु सामान्येन बहु शुद्धरीत्या सर्वत्र प्रचलन् आसीत् तथैव शास्त्रे पुनः पुनः रामायणे बहवः स्थाने तत्र प्रमाणानि दत्तानि तदा संशोधनमपि आवश्यकम् इति महोदय उक्तवान् तथैव अर्थात् अपभाषणः अपि न कृतवन्तः ते तद् अपभाषविषये अपि विस्तृतरूपेण उक्तवान् कथा आसीत् वाक्यं हृदये हर्षं ददाति अर्थात् बहु सुन्दर सरल संस्कृतम् आसीत् तथैव अर्थात् एकस्य शब्दस्य यदि वयं स्वीकुर्वन्ति एकशब्दः संस्कृते तद् बहु गम्भीररीत्या यदि वयं विचारं कुर्वन्ति चेत् तत्र धातु यदि स्वीकृत्य तत्र अर्थमपि अर्थात् एकशब्दस्य बहु गाम्भीर्यरीत्या अर्थम् अस्ति संस्कृतशब्दस्य तस्मात् संस्कृत केवल संस्कृतभाषा न संस्कृति इति द्योतकः अपि अस्ति संस्कृतेः द्योतकः अपि अस्ति तस्मात् संस्कृतभाषा यदा अस्ति इति वयं यद् वक्तुं शक्यते अर्थात् पूर्वमपि तत् आसीत् इदमपि अस्ति यथा दुग्धे दधि कथं भवति दुग्धम् आसीत् पूर्वं तथैव इदानीं दधि रूपेण तद् स्वीकर्तुं शक्यते तथैव संस्कृतभाषा अपि इदानीमपि अस्ति संस्कृतः संस्कृतिः अपि अस्ति तथैव पूर्वमपि आसीत् तत् प्रमाणमपि शास्त्रे महाभाष्ये विषये अपि महोदय स्वीकृत्य बहवः प्रमाणानि दत्तवन्तः यथा किमर्थं लृकारः किमर्थम् इति कोऽपि न तत्र उपयोगं वयं न द्रष्टुं शक्यते तथापि कथं लृकार इति महाभाष्ये भाष्यकारः वदन्ति लृकार इत्युक्ते यत्र सम्यक् रीत्या बालः अपि न वक्तुं शक्यते तत्रापि ल इति उपयुज्य यद् वदन्ति अर्थात् तदपि एकः स्वरः स्वीकृत्य कर्तुं कृतवन्तः शास्त्रे तस्मात् ऋकारः अर्थात् किमपि अन्यद् अर्थात् बहु संस्कृत अर्थात् सम्यक् परिष्कृत सम्यक् कृत्वा अर्थात् शोधनं कृत्वा यद् भाषा अस्ति गीर्वाणभाषा देवभाषा इति तत् संस्कृतम् इति तदपि विषयेन महोदय उक्तवान् पुनः अग्रे
अर्थात महाभाष्येपि अन्ये च भागाः भारते पूर्वभाग वा दक्षिणभाग वा उत्तरभागे वा सर्वत्र संस्कृतस्य प्रमाणं प्राप्तवन्तः वयं प्राप्तुं शक्यते तत्र सर्वत्र आसीत् इति विषयमपि महोदयेन उक्तवान् तथैव एतत् सर्वं विषयं बहु मुख्यविषयेण एव संस्कृतार्थात् सम्यक् रीतेन कृतवान् सम्यक् शोधितम् अस्ति तस्मात् वयं संस्कृतभाषा यदा वयं भाषा अर्थात् किं महोदय न श्रूयते। क्षम्यतां महोदय। महोदय भवतां ध्वनिः किञ्चित् मध्ये स्थगिता अभवत्। श्रोतुं न शक्यते महोदय। भरतजी अस्तु यावत्पर्यन्तं भरतजी आगच्छति तावत्पर्यन्तं किञ्चित् विषयं स्मृतं तद्वदामि। सामान्यं किमपि नास्ति। आञ्जनेयः संस्कृतव्यवहारं तत्र कृतवान्, लक्ष्मणः तस्य सम्यक् निरूपणं कृतवान्। एतेन किं ज्ञायते? श्रीरामः लक्ष्मणः अपि संस्कृतं जानाति स्म। अत एव किल आञ्जनेयः एवं सुष्ठु उक्तवान्, ऋग्वेदभाषी एव एतादृशं वक्तुं शक्नोति इति सर्वं तत्र लक्ष्मणः तस्य निरूपणं कर्तुं शक्तवान्। इदानीं यः पाकं कर्तुमेव न जानाति सः अन्यं कथं वा वक्तुं शक्नोति एषः लवणम् एतावत् स्थापितवान्, मरीचिकाम् एतावत् स्थापितवान् इति। तस्मात् एते अपि नाम अयोध्यादेशे अपि संस्कृतव्यवहारः आसीत् इति एतेन श्लोकेन ज्ञायते। क्षम्यतां मम किञ्चित् विघ्नः अभवत्। तथैव बहु समीचीनरीत्या महोदयेन उक्तवान् इति अहं यदा वक्तुम् इच्छामि तदा बहिर्गत्वा तथैव बहु वयं सर्वे सम्यक् रीत्या श्रुतवन्तः इति अहं मन्ये। संस्कृत किमर्थं संस्कृतस्य प्रमाणं माताजि किमपि अस्ति वा विषयम्? आम्, धर्मसंवर्धनार्थम् अपि शास्त्रस्य पाठनं बहु आवश्यकम् इति अपि केवल ज्ञानं न धर्मम् अपि पालनं बहु आवश्यकम् इति अपि महोदय उक्तवान् इति अपि एकः विचारः अस्ति। यदि संस्कृतं पाठनं पठनं भवति चेत् तर्हि संस्कृतस्य शास्त्रम् अपि पाठितुं शक्यते। लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति। नाम संस्कृतव्यवहारः केवलं व्यवहारः एव नास्ति, धर्मः अपि तेन भवति। संस्कृतसम्भाषणं इदानीं किं महोदय तदेव दशनिमेषपर्यन्तं एकवारं विष्णुनामस्य अध्ययनं दशनिमेषपर्यन्तं संस्कृतसम्भाषणम् इत्युक्ते समानं पुण्यम् अस्ति तत्। अस्माकं मध्ये तुषार नारायण प्रभु अस्ति। बहु धन्यवादः महोदय, भवान् अद्यापि आगत्य अस्माकं कृते उत्तेजनं दातुम् इच्छति।
यदि भवान् किञ्चित् वक्तुम् इच्छति चेत् बहु समीचीनम्। नमो नमः सर्वेभ्यो अत्र उपस्थितान्। भवतां सर्वेषां संस्कृते एवं च संस्कृतसाहित्ये शास्त्रे कियन्तो रुचिः अस्ति तत्तु वयं द्रष्टुं प्रभवामः। सर्वे श्रद्धया अत्रागत्य आद्योपान्त शृणोति एवं च विवेचनामपि करोति। तद्दृष्ट्वा नितराम् अमोदिष्यति। रोहित शर्मणः महोदयैः रामायणस्य यद् वैशिष्ट्यम् अस्ति, महात्म्यम् अस्ति, तत् पुंखानुपुंखरूपेण आद्योपान्त स्वल्पेनैव समयेन सम्यक् प्रतिपादितम् अत्र। तत् श्रवणे नितराम् अमोदिष्यति। अत्यन्त आनन्दं जायते, आह्लादकरम् इति। संस्कृतज्ञानां कृते एवं च शास्त्रेषु विपश्चितानां कृते इदं तु अत्यावश्यकम्। यतो हि रामायणे न केवलं मर्यादा पुरुषोत्तमस्य जीवनं तत्र विरचितमस्ति, अस्माकं कृते कीदृशा जीवनशैलीर्भवेत् तदपि तत्र निरूपितं वर्तते। अतः भवान् यत् प्रचेष्टितं तत्तु नितरां श्लाघनीयम्। भवतां वारं वारम् अभ्यर्थये। किं नास्ति रामायणे? रामायणे सर्वमस्ति। वैयाकरणिकानां कृते येषां हृदि संस्कृतस्य प्रति श्रद्धा वर्तते, तेषां कृतेपि ये व्याकरणं पठितुं वाञ्छन्ति, ज्ञातुं वाञ्छन्ति, तेषां कृते वाल्मीकि महर्षिणा मंगलाचरण रूपेण सर्वसु कारक विभक्तीनां प्रयोगः एकेनैव श्लोकेन कृतम्। तत्तु भवद्भिः प्रतिपादितं। श्रीरामः शरणं प्रथमा विभक्ति, समस्त जगतं रामं विना का गति द्वितीया विभक्ति, रामेण प्रतिहन्यते कलिमलं तृतीया विभक्ति, रामाय सर्वं वशेत् चतुर्थी विभक्ति, रामात् नास्ति परतरं परायणं पंचमी विभक्ति, रामस्य दासोऽस्मि अहं षष्ठी, रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरः। अतः यदा कदाचित् अहं बालान् पाठयामि, अनेनैव रीत्या पाठयामि। रामायणस्य अस्मिन् श्लोकस्य सहाय्येन पाठयामि। तेन बालानामपि सुखबोधनं भवति। एवं च रोहित शर्मणः संस्कृतस्य विषयेपि सम्यक् रीत्या सम्पादितं। संस्कृतस्य माहात्म्यं कीदृशम् अस्माकं प्राचीन भारतवर्षे आसेतु शीतनकं संस्कृतस्य व्यवहारः भाषावत् सामान्य भाषावत् तस्य प्रचलनम् आसीत्, तदपि भवान् प्रतिपादितम् अत्र। अतः मर्यादा पुरुषोत्तमस्य रामायणे न केवलं भक्तिधर्मं प्रतिपादितं, तत्र राष्ट्रधर्मम् अपि प्रतिपादितं। कथं? यदा श्रीरामचन्द्रः सीतायाः उद्धारार्थं श्रीलङ्कायां गतवान् आसन्, तस्मिन् समये लङ्कास्तु ऐश्वर्येण परिपूरिता आसीत्। तद् दृष्ट्वापि श्रीरामः लक्ष्मणं प्रति ब्रवीति यद् अपि स्वर्णमयी लङ्का न मे रोचते लक्ष्मणः, जननी जन्मभूमिश्च स्वर्गादपि गर्यसे। अतः तत्सर्वं वयं रामायणेनैव द्रष्टुं पारयामः। अतः भवतां वारं वारम् अभिवादये। सामान्यरीत्या अस्माकं भागवतस्य श्रवणं, कृष्णकथायाः श्रवणं तु भवति एव, परन्तु रामायणस्य श्रवणं तु कदाचित् एव जायते। तत्तु भवतः श्रीमुखात् अद्य अस्माभिः श्रुतम्। एवं च संस्कृतस्य वैशिष्ट्यमपि रामायणे अत्यन्त प्रौढ संस्कृतस्य व्यवहारः तत्र कृतमस्ति, परन्तु जनानां तत्रापि सुखबोधनं भवति।
अयमेव विशिष्टरचनाशैली तत्र द्रष्टुं वयं प्रभवामः। एवं च संस्कृतं विषये भवान् अयमपि प्रतिपादितं यत् संस्कृत नियमृतभाषा इदमेव अमृता भाषा, तदपि भवद्भिः सम्यक् रूपेण सम्पादितम्। अतः केशी शिक्षा संस्थायाः यत्किमपि क्रियते संस्कृतस्य संरक्षणाय एवं च संस्कृतमाध्यमेनैव शास्त्राणाम् अवगमनाय तत्तु नितरां श्लाघनीयम्। अत्र उपस्थिताः वन्दना मातायाः एवं च वीणा मातायाः सम्यक् रीत्या तेषां स्वकीयं भावम् अत्र प्राचीकटन्। तेषामपि कियन्तो श्रद्धा संस्कृतिः अस्ति, आद्योपान्तते प्रत्यह शृणोति एवं च तद्विषये विवेचनां कृत्वा उपस्थापयति। तत् दृष्ट्वापि नितराम् अमोदिष्यति। अतः अस्माकं सर्वैः सुरसरस्वती एवं च भगवत् श्रीरामकृष्णादि अस्मान् नितराम् अनुगृह्णीयात् इति तान् सम्प्रार्थये। नमो नमः। हरे कृष्ण। धन्यवादः महोदय, बहु धन्यवादः। तथैव सहना माताजी अपि अस्ति अस्माकं मध्ये। हरि ओम। हरि ओम माताजी, किमपि एकवाक्येन किमपि वक्तुम् इच्छति वा? नास्ति, केवलं शृणोमि अहम्। आं माताजी, धन्यवादः। अस्तु, तर्हि सार्धसप्तवादन अभवत् इदानीं। अत्रैव शान्तिपाठं कृत्वा विरमामः। वीणा माताजी शान्तिपाठं करोति वा? अस्तु महोदय। रामचन्द्राय जनकराजजामनोहराय मामकाभीष्टदाय महितमङ्गलम्। रामचन्द्राय जनकराजजामनोहराय मामकाभीष्टदाय महितमङ्गलम्। कोसलेशाय मन्दहासदासपोषणाय वासवादिविनुतसद्वराय मङ्गलम्। रामदासाय मृदुलहृदय कमलवासाय स्वामी भद्रगिरिवराय सर्वमङ्गलम्। रामदासाय मृदुलहृदय कमलवासाय स्वामी भद्रगिरिवराय सर्वमङ्गलम् सर्वमङ्गलम्। हरे कृष्ण। धन्यवादः माताजी। अद्य तु रामायणस्य विषये सर्वत्र राम राम इति श्रुत्वा मङ्गले अन्ते शान्तिपाठे रामस्य ध्यानम् अभवत्। अद्य सर्वेषां कृते पुनः धन्यवादः व्याहरामि। रोहित महोदय प्रथमतः। श्वः अपि तथैव कार्यक्रमः अस्ति, भविष्यति। सर्वेषां पुनः आगच्छन्तु इति अहं प्रार्थये सर्वेषां कृते। श्वः भक्तिवेदान्तस्वामी श्रीलप्रभुपादः, तस्य विषये वासुघोषप्रभु इति तस्य साक्षात् शिष्यः, सः संस्कृतेनैव सम्यक् रीत्या वदन्ति। कृपया आगच्छन्तु। पुनः श्वः 6 वादने एव कार्यक्रमः भविष्यति। धन्यवादः सर्वेषां कृते पुनः। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। धन्यवादः। हरे कृष्ण। हरे हरे। धन्यवाद। धन्यवाद महोदय। धन्यवाद सुमोहिनी।